हरिः ॐ ॐ श्रीगुरुभ्यो नमः। नमः सर्वेभ्यः, सर्वेषां हार्दं स्वागतम्। आदौ प्रार्थनया कक्षाम् आरम्भं कुर्मः। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परन्निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानं देहि स्मृतिं देहि विद्यां देहि सरस्वती, प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकां। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। धन्यवादः सर्वेभ्यः। इदानीम् अस्माकं सप्तमः श्लोकः। कार्पण्यदोषोपहतः स्वभावः, पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे, शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। कार्पण्यदोषोपहतः स्वभावः, पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे, शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। महाप्राण महाप्राण अत्र अनुस्वारानन्तरं धकार अस्ति, अतः पञ्चमवर्णः परसवर्णः नकार। महाप्राण अत्र महाप्राण अस्ति। मान् अत्र तकार अस्ति, अनुस्वारानन्तरं तवर्गस्य अन्तिमवर्ण नकार पवर्ग परसवर्ण भवति अत्र। सो अत्र एवमस्ति। अत्र इदानीं पदच्छेदं पश्यामः। अत्र समस्तपदम् अस्ति। कार्पण्यदोषोपहतः स्वभावः इति सर्वमपि एकवारं वक्तव्यं। समस्तपदम् एतद्। पृच्छामि त्वां धर्मसम्मूढचेताः, तदपि यत् श्रेयः स्यात् निश्चितं ब्रूहि तत् मे, शिष्यः ते अहं शाधि मां त्वां प्रपन्नम्। एवमस्ति पदच्छेदः। अत्र अन्वयम् एवमस्ति। कार्पण्यदोषोपहतः स्वभावः, धर्मसम्मूढचेताः, त्वां पृच्छामि यत् निश्चितं श्रेयः स्यात् तत् मे ब्रूहि, अहं ते शिष्यः त्वां प्रपन्नं मां शाधि इति सुलभमस्ति। अनन्तरं पदार्थः एवमस्ति। कार्पण्यदोषोपहतः स्वभावः इति अत्र कार्पण्य इत्युक्ते कृपणस्य भावः कार्पण्य इति वदति। अत्र यः दातुं न इच्छति सः कृपणः इति। अत्र कार्पण्यः अर्जुनस्य स्वभावः इति वदति, अर्जुनः एव इति। अत्र ददाति इति न, अन्यत् विषयम् अत्र अन्यत् अर्थः भवति। अत्र तस्य स्वमनः इति अर्थं भवति, अर्जुनस्य मनः इति अर्थं भवति कार्पण्यस्य भावः इति। अत्र स्वल्पमपि वितक्षति नाक्षयते सः कृपणः इति लोके प्रसिद्धः उक्तम् अस्ति। परन्तु अत्र अर्जुनस्य मनः इति भावः एव अत्र ज्ञायते। अनन्तरं अन्यत् अपि अर्थमस्ति, लुब्धत्वदोषेण नष्टस्वभावः इति, तद् अपि अर्थः अस्ति। पृच्छामि प्रश्नं करोमि इति अर्थं। त्वाम् अत्र त्वाम् इत्युक्ते अत्र भगवन्तम् इति।
धर्मसम्मूढचेताः अत्र धर्मे मूढमनस्कः तदपि अर्जुनस्य एव भवति मे मम यत् निश्चितं श्रेयः यत् असिग्ध अस संदिग्धम् अत्र हितं मम कृते यत् हितम् अस्ति तदिति स्यात् इति भवेत् इति तत् ब्रूहि तद् वद इति अहं ते शिष्यः अहं तव शिष्यः अस्मि इति शासनीयाः इति अपि त्वां प्रपन्नं त्वाम् उपगतं मां शाधि माम् उपदिश अनन्तरं सारांशः एवम् अस्ति एते सर्वे मदीयाः अत्र स्थिताः सर्वे मदीयाः तस्मात् एतेषां न किञ्चिदपि हानिः भवेत् इति लुब्धत्वेन दोषेण इदानीं मम विचारशक्तिः नष्टा अस्ति धर्मविषये मम चेतः सम्मूढम् अस्ति अतः पृच्छामि इदानीं मम यत् असन्दिग्धं श्रेयः तत् त्वं वद अहं त्वामेव शरणं गतः अस्मि माम् उपदिश इति अत्र अर्जुनः वदति अत्र किञ्चित् वदामः अत्र कार्पण्यः दोषेण अत्र अस्ति किल अत्र दूषितः स्वभावः यस्य अस्ति इति एतदपि अर्जुनस्य विशेषणं भवति अर्जुनस्य स्वभावः मनस्थितिः इति अत्र अस्ति अनन्तरं धर्मसम्मूढचेताः अत्र धर्मे यः सम्मूढः अस्ति तस्य चेतः इति अपि अत्र अनन्तरम् अर्जुनस्य इति कारणेन धर्मसम्मूढचेताः भवति इति अर्जुनः अत्र शब्दस्य अर्थः कः धर्मः इत्युक्ते न धर्मः इत्यस्मिन् विवेकः तस्य चेतसः सम्मूढः त्वं वर्तते इत्यस्मिन् अर्थे तत्र धर्मसम्मूढचेताः इति भवति अत्र बहुवचनम् इति न अत्र चेताः इत्युक्ते बहुवचनं न एकवचनम् एव अस्ति अत्र कृष्णः अर्जुनं पृच्छति अर्जुनः कृष्णं प्रति वदति किं वक्तुं प्रार्थनां करोति चेत् यद् निश्चितं श्रेयः स्यात् तद् मे मह्यं ब्रूहि इति तद् कीदृशं श्रेयः वर्तते निश्चितं श्रेयः इति तद् मह्यं वदतु इति उक्तवान् अनन्तरं कार्पण्यदोषात् स्वभावः धर्मसम्मूढचेताः अर्जुनः अहं त्वां कृष्णं पृच्छामि किम् इति निश्चितं श्रेयः किम् इति स्यात् तद् मह्यं वद इति सः अर्जुनः वदति अहं तव शिष्यः त्वां प्रपन्नं मां शाधि इति वदति अत्र एवं किमपि किञ्चित् अस्ति अत्र कथम् अस्ति अत्र दोषेण तस्य स्वभावः मनः हतः इति अर्जुनस्य ब्रह्मज्ञानं नास्ति अतः सः कृपणः तादृशदोषेण तस्य स्वभावः हतः यदि ब्रह्मज्ञानं तस्य सर्वं न चिन्तयति युद्धं करोति इति अत्र भावः अत्र अनन्तरं धर्मसम्मूढचेतः अत्र चेतशब्दस्य अर्थः बुद्धि इति अत्र भवति अर्थः तस्य बुद्धिः मोहाविष्टः भवति यस्य बुद्धिः इत्युक्ते अर्जुनस्य बुद्धिः मोहाविष्टः भवति किमर्थम् अत्र कुत्र तस्य मोहः वर्तते चेत् तत्र धर्मविषये तस्य मोहः वर्तते कः धर्मः कः अधर्मः इत्यत्र तस्य विवेकः नास्ति मूढत्वात् इत्यस्मिन् अर्थे धर्मसम्मूढचेताः इति अत्र उच्यते अत्र निश्चितम् इत्यस्य निश्चितं श्रेयः नाम त्वं निश्चयेन ब्रूहि इति ऐकान्तिकम् आत्यन्तिकम् इति अर्थः अत्र तादृशं साधनानन्तरम् अवश्यं भवितव्यम् इति ऐकान्तिकत्वम् इति अनन्तरं जातस्य अविनाशः इति आत्यन्तिकत्वम् इति एतद् अन्यथा व्याख्यानकारः उक्तवान् अस्ति अत्र यदि यागकरणेन पुण्यं वयं प्राप्नुमः तेन पुण्येन स्वर्गप्राप्तिः भवति यावत् समयं यावत् कालं तत् स्वर्गं भवति ततः परं वयं प्रत्यागच्छामः इति शास्त्रं वदति इति अहम् अनुशासनयोग्यः अस्मि अतः अहं शिष्यः एव भवामि इति अत्र करुणया मां शिक्षया शरणागतम् अस्मि एतद् ब्रह्मविज्ञानार्थं सः शिष्यः श्रोत्रियं ब्रह्मनिष्ठं गुरुम् एव अभिगच्छेत् इति अत्र वयं जानीमः अत्र अस्तु इदानीं कार्पण्यदोषोपहतः स्वभावः
पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। श्रीलता रामकुमार भगिनी। राम राम भगिनी। कार्पण्य दोषोपहतः स्वभावः कार्पण्य दोषोपहतः स्वभावः कार्पण्य दोषोपहतः स्वभावः पृच्छामि पृच्छामि त्वां त्वां धर्मसम्मूढचेताः धर्मसम्मूढचेताः यत् श्रेयः यत् श्रेयः स्यात् स्यात् निश्चितं निश्चितं ब्रूहि ब्रूहि तत् तत् मे शिष्यः ते शिष्यः ते अहम् अहं शाधि शाधि मां मां त्वां प्रपन्नम्। त्वां प्रपन्नम् कार्पण्यदोषोपहतः स्वभावः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां पृच्छामि त्वान् एवं न वक्तव्यं। त्वान् आम् इति उक्त्वा अत्र स्टाप् मा करोतु, एवं आम् करोतु। अहं यद् वदामि तदेव वदतु। आम् भगिनि पृच्छामि त्वां पृच्छामि त्वाम् धर्मसम्मूढचेताः धर्मसम्मूढचेताः यच्छ्रेयः यच्चेयः स्यान्निश्चितं स्यान्निश्चितं ब्रूहि तन्मे ब्रूहि तन्मे शिष्यस्तेऽहम् शिष्यस्तेऽहम् मां त्वां प्रपन्नम्। मां त्वां प्रपन्नम् कार्पण्यदोषोपहतः स्वभावः कार्पण्यदोषोपहतः स्वभावः अत नास्ति हत हत हतः स्वभावः हतः स्वभावः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे यच्चेयस्यान्निश्चितं ब्रूहि तन्मे तेन यच्चेयस्यान्निश् यच्छ्रे अत्र आं भगिनि प्रथमचकार द्वितीयचकार अत्र रेप अपि श्रे आं इति वक्तव्यम् एतद् आं भगिनि यच्छ्रे यच्छ्रेय श्रेयन यच्छ्रेयस् यच्छ्रे यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे
शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम् शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम् शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम् कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम् यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् फुल् स्टॉप कार्पण्यतोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् सम्यक् रश्मि राव भगिनी कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वं धर्मसम्मूढ पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वं प्रपन्नम् त्वां शाधि मां त्वं प्रपन्नम् त्वं नास्ति त्वां त्वां कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मं त्वां प्रपन्नम् मान् त्वां प्रपन्नम् मां त्वां प्रपन्नम् धन्यवादः रमणी राजलक्ष्मी भगिनी यस् मैम कार्पण्यदोषे भगतः स्वभावः दोषो भगिनि शे नास्ति दोषो कार्पण्यदोषो भगतः स्वभावः पृच्छामि त्वां पृच्छामि नास्ति त्वां बकार नास्ति पकार पृच्छामि अन्यतर्थं पृच्छामि पृच्छामि त्वां धर्मसम्मूढचेतः यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् कार्पण्यदोषे भगतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् थैंक यू प्राक्टिस् करोतु बहु मिस्टेक्स् भवति Ramani Rajalakshmi Bhagini, please wait after the class. Do not leave the meeting. Padma Priya Bhagini.
कार्पण्यदोषापहतस्वभावः भगिनि दोषाप अस्ति वा? दोषोप हा कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्म सम्मूढचेताः यच्छ्रेयस्यान्निशितं ब्रूहि तन्मे निश्चि डबल हा निश्चितं हम्म. यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शादिमान् आम् नास्ति हम शिष्यस्तेऽहम् अहम् इति अत्र अहम् इति न वदति खलु शिष्यस्य देहं न शादिम् न न शिष्यस्तेऽहम् शिष्यस्तेऽहं शादिमान् त्वां प्रपन्नम् कार्पाण्यदोषो कार्पाण्य नास्ति कार्पण्य कार्पण्यदोषोपहतस्भावः अतः स्वभावः हतस्वभावः कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्य तेऽहं शादिमान् त्वां प्रपन्नम् अत्र शिष्यस्ते शिष्यः ते अहम् ओके शिष्यस्तेऽहं शादिमान् त्वां प्रपन्नम् KS रेवती भगिनी दोषो भगत् कार्पण्यदोषो भगत स्वाभः स्वभावः स्वभाः वकर भावः स्वभावः स्वभावः कार्पण्यदोषो भगतस्वभावः भावः पृच्छामि त्वां धर्मसम्मूढश्वेताः यश्रेयसन्न्यासितं सन्यासी नास्ति भगिनि निश्चितं ब्रूहि तन्मे शिष्यस्यहं शादिमान् त्वां प्रपन्नम् शिष्यस्तेऽहं शादिमान् त्वां प्रपन्नम् कार्पण्यदोषो भगत् स्वभावः रैटा मैडम स्वभावः पृच्छामि त्वां धर्मस्मूढे चेताः निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शादिमान् त्वां प्रपन्नम् अहं वदामि अत्र पाठयामि खलु एकस्य कृते सा उक्तवती खलु अत्र पुनरावर्तनं कृतवती खलु अत्र भवन्तः सर्वे म्यूट् मध्ये वक्तव्यं तत्समये आगच्छति नो चेत् एवमेव आगच्छति अन्यत्र गच्छति अत्र कोऽपि उक्तवन्तः भवन्तः अन्यत्र गच्छति तद् न दृष्टवन्तः अत्र आह्वयति चेत् किमपि वदति सम्यक् न खलु तद् कोऽपि उक्तवन्तः खलु तद् समये एव भवन्तः म्यूट् मध्ये कृत्वा अपि वदतु पुनरावर्तनं करोतु आगच्छति सर्वं सम्यक् आगच्छति नो चेत् न अग्रे गच्छामः न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम्
अवाप्य भूमावसपत्नवृद्धम् राज्यं सुराणामपि चाधिपत्यम् न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नवृद्धम् राज्यं सुराणामपि चाधिपत्यम् पदच्छेदः न हि प्रपश्यामि मम अपनुद्यात् यत् शोकं उच्छोषणम् इन्द्रियाणाम् अवाप्य भूमौ असपत्नं रुद्धं राज्यं सुराणाम् अपि च अधिपत्यम् एवं पदच्छेदः भवति। अन्वयम् एवं भवति भूमौ असपत्नं रुद्धं महत् राज्यं सुराणाम् अधिपत्यं च अवाप्य अपि स्थितस्य मम यत् इन्द्रियाणाम् उच्छोषणं शोकम् अपनुद्यात् तत्कर्म इति न हि प्रपश्यामि इति अन्वयं भवति। पदार्थवयम् एवमस्ति अत्र भूमौ अत्र भूमौ इति भूमि इति जानाति किल महीतले इति भूमौ इति महीतले असपत्नं प्रतिस्पर्धि विरहितम् इति रुद्धं धनधान्यादिभिः समृद्धम् अत्र समृद्धम् अन्यत् सर्वमपि समृद्धम् इति अत्र रुद्धम् इति राज्यं च अत्र राज्यम् अपि च इति सुराणाम् अत्र सुरा जानाति सुराणाम् अत्र देवानाम् इति अर्थम् अधिपत्यं स्वामित्वम् इति भवति देवानां स्वामित्वम् एव भवति इति अनन्तरम् अवाप्य अपि प्राप्य अपि मम एव इन्द्रियाणाम् एव उच्छोषणं शोषकम् इति भवति शोषकम् अत्र शोकं दुःखं यत् अपनुद्यात् यत् दूरीकुर्यात् इति भवति तत् अनन्तरं न हि प्रपश्यामि अत्र विशेषतः न पश्यामि इति पदार्थः भवति। अत्र सारांशः एवम् अस्ति अत्र किञ्चित् वदामः अत्र कार्पण्यदोषेण हतस्वभावः इति पूर्वतनश्लोके वयं दृष्टवन्तः खलु सः अर्जुनस्य स्वभावः अस्ति कार्पण्यदोषोपहतस्वभावः धर्मसम्मूढचेताः इति अर्जुनः शरणागतः भवति कृष्णे अतः पुनः एतदपि अस्माकं यद् श्रेयः भवति तद् निश्चितं वद इति उक्तवान् पूर्वतनश्लोके अपि सः शरणागतं करोति अहं तव शिष्यः अस्मि अधुना त्वयि प्रपन्नः अस्मि तादृशं मां शाधि इति अर्जुनः वदति अत्र अर्जुनस्य कृपणत्वं दृश्यते तस्य स्वभावः उपहतः अस्ति धर्मसम्मूढचेताः इत्यादि दृष्टवन्तः वयम् इदानीम् अत्र 4 श्लोकाः अपि भिन्नवृत्तेन रचितमस्ति तदपि दृष्टवन्तः अधुना एतद् श्लोकम् अस्ति अत्र शोकः अस्ति अत्र शोकः कीदृशः शोकः इत्युक्ते इन्द्रियाणाम् उच्चोषणशोकम् इति अत्र प्रपश्यामि अत्र नेत्राभ्याम् अपि गृहीतं भवति इति अर्थं भवति पश्यामि अत्र ज्ञानं प्राप्नोमि इति एतद् श्लोकं भवति अत्र इत्यत्र न हि जानामि इति अत्र मया भूमौ अस्यां निष्कण्टकं समृद्धं राज्यं प्राप्येत देवानां च अधिपत्यं लभ्येत तथापि इन्द्रियाणां विशेषकः अयं शोकः गुरुबान्धवादीनां हनने नेच्छया समुत्पन्नः येन धूरीभवति तादृशं किमपि कर्म न पश्यामि इति अत्र देवानाम् अधिपतिः इन्द्रः एतदेव अत्र पूर्वतनश्लोके अर्जुनस्य शरणागतं दृष्टवन्तः ततः परम् अस्मिन् श्लोके शरणागतः अर्जुन कृष्णं प्रति वदति यद्यद् श्रेयः न भवति इति सूचयितुम् अयं श्लोकः येन मम शोकः न निवार्यते तन्नाम यद्यद् मम शोकनिवारणार्थम् उपायम् अस्ति वरम् अस्ति तद् वदतु इति तस्य श्लोकस्य तात्पर्यम् अस्ति। इदानीं श्लोकं गच्छामः न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नं रुद्धं
राज्यं सुराणामपि चाधिपत्यम् अत्र गुरुमूर्ति महोदय अत्र द्वित्वमस्ति किञ्चित् पश्यतु Yes, ma'am. न हि Nahi, एकवारं nahi, प्रपश्यामि prapashyami, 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 मम mama, mama, अपनुद्यात् apanudyad, abanudyad, अत्र सन्धि अस्ति apanudyad. तकार वदतु अपनुद्यात् इति वदतु अनन्तरं नुद्याद् भवति Oh, yes, अपनुद्यात् abanudyad, abanudyad, abanudyad. यत् शोकं Yat shokam, उच्चोषणम् uchchoshana, uchchoshana, इन्द्रियाणाम् indriyana, अवाप्य avapya, भूमौ bhumau, असपत्नम् asapatnam, रुद्धं ruddham, राज्यं rajyam, सुराणाम् surana, अपि च apicha, अधिपत्यम् adipatyam, न हि प्रपश्यामि nahi prapashyami, ममापनुद्याद् mamapanudyad, यच्छोकमुच्छोषणमिन्द्रियाणाम् यच्चोहमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् वाप्यभूमा वसपत्नमृद्धम् राज्यं सुराणामपि राज्यं सुराणामपि चाधिपत्यम् चाधिपत्यम् न हि प्रपश्यामि ममापनुद्याद् हि प्रपश्यामि ममापनुद्यात् हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् यच्चोहमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नवृद्धम् वाप्यभूमावसपत्नमृद्धम् अवाप्यभूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् राज्यं सुराणामपि चाधिपत्यम् राज्यं सुराणामपि चाधिपत्यम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् न हि प्रपश्यामि ममापनुद्यात् न हि प्रपश्यामि ममापनुद्यात् यच्चोहमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् अवाप्यभूमावसपत्नमृद्धम् राज्यं सुराणामभिचाधिपत्यम् वाप्यभूमावसपत्नमृद्धम् राज्यं सुराणामभिचाधिपत्यम् न हि प्रपश्यामि ममानुपत्यात् यच्चोहमुच्चोषणमिन्द्रियाणाम् वाप्यभूमावसपत्नमृद्धम् राज्यं सुराणाम् अभिचाधिपत्यम् न हि प्रपश्यामि ममानुपत्यात् यच्चोहमुच्चोषणमिन्द्रियाणाम् अवाप्यभूमावसपत्नमृद्धम् राज्यं सुराणामभिचाधिपत्यम् अनुराधा संपत् भगिनी न हि प्रपश्यामि
न हि प्रपश्यामि ममापनुद्यात् न यच्छो न हि प्रपश्यामि ममापनुद्यात् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्न वृद्धम् राज्यं सुराणामपि चाधिपत्यम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नवृद्धम् राज्यं सुराणामपि चाधिपत्यम् कमला मुतालिक देसाई भगिनी कमला मुतालिक देसाई भगिनी न हि प्रपश्यामि ममापनुद्यात् न हि दीर्घमस्तु न हि अष्ट न हि प्रपश्यामि ममापनुद्यात् मुच्छो चो यच्छोकमुच्छोषणमिन्द्रियाणाम् मुच्छो न मुच्छो मुच्छो मुच्चा चकार मुच्छो मुच्छो आ इन्द्रियाणाम् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् हरिणी प्रिया भगिनी न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् श्रीदेवी मेहता भगिनी न हि प्रपश्यामि ममाप्नुद्यात् ममाप्न न मम प सम्पूर्णं वक्तव्यं हा लन्तमस्तु न हि प्रपश्यामि ममाप्नुद्यात् नो ममाप नुद्यात् ममापनुद्यात् ममापनुद्यात् न हि प्रपश्यामि दीर्घ नास्ति न हि प्रपश्यामि ममापनुद्यात् न हि प्रपश्यामि ममापनुद्यात् यच्छोकम् उच्छोषणमिन्द्रियाणाम् यच्छोकम् उच्छोषण मकार अपि श्रोतव्यं यच्छोकम् उच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकम् उच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् अग्रिमश्लोकं पश्यामः सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः पदच्छेदः सञ्जयः उवाच एवम् उक्त्वा हृषीकेशं गुडाकेशः परन्तप
न योत्स्ये इति गोविन्दम् उक्त्वा तूष्णीं बभूवः इति। अत्र अन्वयम् एवम् अस्ति। परन्तप अत्र सम्बोधनम् अस्ति। ऋषिकेशम् एवम् उक्त्वा गुडाकेशः न योत्स्ये इति गोविन्दम् उक्त्वा तूष्णीं बभूव इति अन्वयम् अस्ति। सुलभम् अस्ति। अनन्तरं पदार्थं पश्यामः। तत्र परन्तप परन्तप इत्युक्ते किम् इति वयं पूर्वे दृष्टवन्तः। अत्र हे धृतराष्ट्र इति सम्बोधनं परन्तप इति। ऋषिकेशं श्रीकृष्ण ऋषिकानाम् ईशः तत्पूर्वं दृष्टवन्तः किल श्रीकृष्णः। एवम् अनेन प्रकारेण उक्त्वा कथयित्वा गुडाकेशव गुडकानाम् ईशः गुडाकेशः अर्जुनः इति। अनन्तरं न योत्स्ये इति युद्धं न करिष्यामि इति। गोविन्दम् अत्र गाः विन्दति इति गोविन्द इति पूर्वं दृष्टवन्तः। गोविन्दं कृष्णम् इति अत्र उक्त्वा कथयित्वा तूष्णीं तूष्णीमिति मौनी इति बभूवः अभवत् किल इति अर्थं भवति अत्र। अनन्तरम् अत्र सारांशः एवं भवति। अर्जुनः अनेन प्रकारेण कृष्णम् उक्त्वा एतत् सर्वं कृष्णं प्रति उक्त्वा अहं युद्धं न करिष्यामि इति तस्य स्व आशयं च निवेद्य तूष्णीम् अभवत् इति सञ्जयः धृतराष्ट्रं प्रति अवदत् उक्तवान् इति अत्र अर्थं भवति। किञ्चित् सम्यक् अस्ति सुलभमस्ति किमपि नास्ति अत्र सर्वम् इदानीं पर्यन्तं येन प्रकारेण सः उक्तवान् किल सर्वम् उक्त्वा अत्र अहं युद्धं न करिष्यामि इति उक्त्वा तूष्णीम् अत्र मौनं कृतवान् मौनेन अत्र अभवत् मौनम् अभवत् इति अत्र सञ्जयः धृतराष्ट्रं प्रति उक्तवान् इति अर्थम्। अत्र सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। एतद् अनुष्टुप् छन्दसि अस्ति अत्र। ओके कविता के भगिनी राम राम भगिनी। सञ्जयः उवाच एवम् उक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्ये इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। अत्र मिलित्वा नास्ति बभूवः इति। सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः।
संजय उवाच संजय उवाच संजय उवाच एवमुक्त्वा ऋषिकेशम् एवमुक्त्वा ऋषिकेशम् एवमुक्त्वा ऋषिकेशम् गुडाकेशः परन्तप गुडाकेशः परन्तप गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् न योत्स्य इति गोविन्दम् न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः उक्त्वा तूष्णीं बभूवः उक्त्वा तूष्णीं बभूवः संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णं बभूवः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः समय फुल श्लोक संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः राजेश्वरी नंदकुमार भगिनी। संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परं तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परं तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः सम्यक् ललिता सत्यनारायणन् भगिनी। Yes, ma'am. ये संजय उवाच एवं मुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः सम्यक् भुवना बालाजी भगिनी। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः सरोजा जीवन भगिनी। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप गुडाकेश नास्ति गुडाकेश एव
गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। सम्यक्। अग्रिमश्लोकम्। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः। अत्र पदच्छेदम् एवमस्ति। तम् उवाच ऋषिकेशः प्रहसन् इव भारत सेनयोः उभयोः मध्ये विषीदन्तम् इदं वचः। अत्र पदार्थः भारत इति सम्बोधनम् अस्ति। हे भरतकुलोद्भवः धृतराष्ट्रः इति अत्र धृतराष्ट्रं प्रति सञ्जयस्य अत्र सम्बोधनं। ऋषिकेशः अत्र श्रीकृष्णः प्रहसन् इव हासं कुर्वन् इव इति उभयोः अत्र द्वयोः सेनयोः मध्ये अत्र सैन्ययोः मध्ये विषीदन्तं विषादम् अनुभवन्तम् इति तम् अर्जुनम् इति विषादेन अस्ति किल सः अर्जुनः एव। इदं वचः एतद् वचनम् उवाच उक्तवान् इति अत्र अन्वयम् एवमस्ति। भारत अत्र सम्बोधनं ऋषिकेशः प्रहसन् इव उभयोः सेनयोः मध्ये विषीदन्तं तम् इदं वचः उवाच इति अत्र सारांशम् एवं भवति। हे धृतराष्ट्र अनेन प्रकारेण अर्जुनः सैन्ययोः मध्ये विषादम् अनुभवन् अतिष्ठन् तदा भगवान् श्रीकृष्णः तम् उद्दिश्य प्रहसन्निव एतद् वचनम् अवदत् इति अस्ति। अत्र इदं वचः अत्र इत्युक्ते नात्वेऽहं जातुनासम् इत्यादारभ्य इति अत्र अहं त्वां सर्वेपोभ्यः मोक्षयिष्यामि मा शुचः इति पर्यन्तं तद् इत्यर्थः अत्र वचनं भवति। अत्र अन्यत् व्याख्यानकारः अत्र उक्तवान् अस्ति। एतद् किञ्चित् एव अस्ति, सम्यक् सुलभम् अस्ति, क्लिष्टं न भवति अत्र। अस्तु। तमुवाच अत्र ओके। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः। कारयामि वा भगिनि? अस्तु, निमिषम् एकम्। गीता अण्णादुरै भगिनि। भगिनि। तम् भगिनि எனக்கு வாய்ஸ் வருது। तं न श्रूयते वा? भगिनि। तम् उवाच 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 हृषीकेशः ऋषिकेशः ऋषिकेशः प्रहसन् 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 इव भारत इव भारत इव भारत सेनयोः उभयोः सेनयो उभयो न सेनयो सेनयोः उभयोः सेनयोः उपयोः सेनयोः उपयोः उभय उभयोः सेनयोः उभयोः मध्ये सेनयोः मध्ये
मध्ये विषीदन्तं विषीतन्तं विषीतन्तं तन्तं नास्ति दकार विषीदन्तं विषीदन्तं विषीदन्तम् इदं वचः इदं वचः इदं वचः तमुवाच ऋषिकेशः तमुवाच कृषिकेशः तमुवाच कृषिकेशः प्रहसन्निव भारत प्रहसन्निव भारत प्रहसन्निव भारत सेनयोरुभयोर्मध्ये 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 विषीदन्तमिदौ वचः विषीदन्तमिदं वचः विषीदन्तमिदं वचः इदौ वकार अस्ति किल अत्र मिदौ वचः इदौ विषीदन्तमिदौ वचः तमुवाच विषीदन्तमिदौ वचः तमुवाच ऋषिकेशः तमुवाच कृषिकेशः तमुवाच कृषिकेशः तमुवाच ऋषिकेश ऋषिकेशः न श्रूयते वा कृषिकेशः तमुवाच कृषिकेशः किञ्चित् अन्यत् उक्तवती तमुवाच ऋषिकेशः तमुवाच ऋषिकेशः च नास्ति भगिनि केश ओके केशः ओके तमुवाच कृषिकेशः तमु दीर्घमस्तु तमुवाच ऋषिकेशः तमुवाच तमुवाच ऋषिकेशः प्रहसन्निव भारत प्रहसन्निव भारत प्रहसन्निव भारत सेनयोरुभयोर्मध्ये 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 विषीदन्तमिदौ वचः विषीदन्तमिदौ वचः विषीदन्तमिदौ वचः तमुवाच ऋषिकेशः प्रहसन्निव भारत तमुवाच ऋषिकेशः प्रहसन्निव भारत तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः तमुवाच तमुवाच नास्ति तमुवाच ऋषिकेशः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः
श्वः पश्यामः। इदानीं समापयामः। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः। यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादः सर्वेभ्यः।